जय श्री शनिदेव। आज आसतु श्रवण करवा शनि कवच। शनि कवच पाठ करवा बा श्रवण करवा द्वारा शनिदेवंकर कृपा लाभ होता है एवं जातक शनिंकर अशुभ प्रभाव शनि पीड़ा दूर होता है। यह सर्व सौभाग्य प्रदान करने सह जीवनर समस्त समस्या को नियंत्रण करिबारे सहाय्य करिथाए। शनि कवच को वज्र पंजर मध्य कहुए, जहाँ शरीरर प्रत्येक अंग को सुरक्षा देइथाए एवं नकारात्मक शक्ति को दूरेई रखे। एही कवच पाठ करने द्वारा बा श्रवण करने द्वारा मनरु अजना भय और मानसिक अशांति दूर होता है। जातकरे शनि 7.5 अढ़ेया अष्टम किंबा द्वादश स्थान रे जदि शनि थांती तेबे एही शनि कवच पाठ किंबा श्रवण कले ताहा दूर होता है। आसतु आज श्रवण करवा शनि कवच। शनि कवच पाठ। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनि पीडाहरं महत् कवचं शनिराजस्य शौर्यैरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनिश्चर प्रीतिकरं सर्वसौभाग्यदायकम् अथ श्री शनि कवचम्। ॐ श्री शनिश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष पातु यमभ्राता कुक्षिं पातोषितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममन्तकः पातु यमजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। फलश्रुति इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्त मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्त सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। इति श्री ब्रह्माण्डपुराणे ब्रह्मनारद संवादे शनि वज्रपञ्जर कवचं सम्पूर्णम्। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनि पीडाहरं महत् कवचं शनिराजस्य शौर्यैरिदमनुत्तमम् कवचं देवतावासं
वज्रपञ्जरसङ्गकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चर पातु फालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातु शीतस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरो ममान्तकः पातु यमजानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थ मृत्युस्थानगतोऽपि वा। कलत्रस्थगतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थ सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्यनिर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु। इति श्री ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनि वज्रपञ्जर कवचं सम्पूर्णम्। शनि कवच पाठ। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौर्यैरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसङ्गकम्। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्री शनिकवचम्। ॐ श्री शनैश्चरः पातु फालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्ष पातु यमभ्राता कुक्षिं पातु शीतस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमजानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि
रक्षेन्मे सूर्यनन्दनः। फलश्रुति इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थ मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्त सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं सम्पूर्णम्।
शनि कवच पाठ। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्यैरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसङ्गकम् शनिश्चर प्रीतिकरं सर्वसौभाग्यदायकम् अथ श्री शनि कवचम्। ॐ श्री शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्य पातु यमभ्राता कुक्षिं पातोषितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममन्तकः पातु यमजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। फलश्रुति इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थ मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्त सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। इति श्री ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनि वज्रपञ्जर कवचं सम्पूर्णम्। शनि कवच पाठ। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्यैरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसङ्गकम् शनिश्चर प्रीतिकरं सर्वसौभाग्यदायकम् अथ श्री शनि कवचम्। ॐ श्री शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्य पातु यमभ्राता कुक्षिं
पातोषितस्तथा नाभिङ्ग्रह पतिः पातु मन्दः पातु कटिं तथा उरुममन्तकः पातु यमजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। फलश्रुति इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्त मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्तो सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्निर्मितं पुरा द्वादशाष्टमजन्मस्त दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। इति श्री ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनि वज्रपञ्जर कवचं सम्पूर्णम्। शनि कवच पाठ। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसङ्गकम् शनिश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्री शनि कवचम्। ॐ श्री शनिश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्य पातु यमभ्राता कुक्षिं पातोषितस्तथा नाभिङ्ग्रह पतिः पातु मन्दः पातु कटिं तथा उरुममन्तकः पातु यमजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। फलश्रुति इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्त मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्तो सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्
इत्येतत् कवचं दिव्यं शौर्यैर्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं सम्पूर्णम्। शनिकवचपाठ। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौर्यैरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिकवचम्। ॐ श्रीशनैश्चरः पातु फालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्ष्य पातु यमभ्राता कुक्षिं पातोषितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरुममन्तकः पातु यमचानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। फलश्रुति। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थ मृत्युस्थानगतोऽपि वा कलत्रस्थो। शनिकवचपाठ। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौर्यैरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिकवचम्। ॐ श्रीशनैश्चरः पातु फालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्ष्य पातु यमभ्राता कुक्षिं पातोषितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरुममन्तकः पातु यमचानुयुगं तथा।
पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। फलश्रुति इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्त मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्तो सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं सम्पूर्णम्। शनिकवचपाठ। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्यैरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनिश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिकवचम्। ॐ श्रीशनिश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्य पातु यमभ्राता कुक्षिं पातोषितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममन्तकः पातु यमजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। फलश्रुति इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्त मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्तो सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान्
सर्वान्नाशयते प्रभुः। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं सम्पूर्णम्। शनिकवचपाठ। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्यैरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनिश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिकवचम्। ॐ श्रीशनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्य पातु यमभ्राता कुक्षिं पातोषितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममन्तकः पातु यमजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। फलश्रुति। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। शनिकवचपाठ। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्यैरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनिश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिकवचम्। ॐ श्रीशनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्य पातु यमभ्राता कुक्षिं पातोषितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममन्तकः पातु यमजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। फलश्रुति। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्त
मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्तो सूर्यसुते व्यये जन्मदितियगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवच